शनिवज्रपञ्जरकवचं विनियोगा ॐ अस्य श्रीशैनेश्वरवज्रपञ्जरकवचस्य कश्यपऋषिः श्री श्रीशैनेश्वरः देवता श्रीशैनेश्वरपित्यर्थे जपे विनियोगः ऋष्यादिन्यासः शिरसि कश्यपऋषये नमः अनुष्टुपछन्दसे नमः हृधि श्रीशैनेश्वरदेवताय नमः सर्वङ्गे श्रीशैनेश्वरपित्यर्थे यपे विनियोगाय नमः अथ धानं नीलाम्बरो नीलवपु किरीटी घृतस्थितकरो चतुर्भुजा सूर्यसुता प्रसन्ना सदा मम स्यादवरदा प्रशान्ताः ब्रह्म उवाच शृणुद्भौशया सर्वे शनिपीडा हमः कवचं शनिराजस्य सौरेरीदमनुत्तमं कवचं देवतावासम् वज्रपञ्जरसंज्ञकं शैनेश्वरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्रीशैनेश्वरा पातु भालं मे सूर्यनन्दनां नेत्रे छायात्मजा पातु पातु कर्णोयमानुजाः नासां वैव पातु मुखं मे भास्करा सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजाः स्कन्दो पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यम भ्राता कुक्षीपापसितस्तथाः नाभिङ्ग्रहपतिः पातु मन्दः पातु कटिं तथाः गुरोममान्तकाः पातु यमो जानुयुगं तथाः पादौ मन्दगति पातु सर्वाङ्गं पातु पिम्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनाः फलश्रुतिः इत्येतत्कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तश्च जायते पीडा पीतो भवति सूर्यजः व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदाशनीः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पटते नित्यं न वीडाजायते क्वचि इत्येतत्कवचं दिव्यं सौरेर्यनिर्मितं पुरा द्वादशाष्टमजन्मस्त दोषानाशयते सदा जन्मदग्नास्थितान दोषा सर्वानाशय ते प्रभु इश ब्रह्म नारद संवादे शनी वज्रपंजर कवच संपूर्ण आपल्या समर्पण मराठी चॅनलचा व्हिडिओ आवडल्यास लाईक सबस्क्राईब व शेअर करायला विसरू नका व नवीन व्हिडिओसाठी बेल आयकॉन प्रेस करा धन्यवाद